भविष्यपुराणम् उत्तरपर्व सप्तनवत्यधिकशततमोऽध्यायः गुडाचलदानविधिवर्णनम्। श्रीकृष्णोवाच अतः परं प्रवक्ष्यामि गुडपर्वतमुत्तमम् यत्प्रदानान् नरस्वर्गं प्राप्नोति सुरपूजितम्। उत्तमो दशभिर्भारैः मध्यमः पञ्चभिस्तथा त्रिभिर्भारैः कनिष्ठः स्यात् तदर्धेनाल्पको मतः। तद्वदामन्त्रणं पूजां हेमवृक्षसुरार्चनम् विष्कम्भपर्वतास्तत्र सरांसि वनदेवताः। होमं जागरणं तद्वल्लोकपालादिवासनम् धान्यपर्वतवत् कुर्यात् इमं मन्त्रमुदीरयेत्। यथा देवेषु विश्वात्मा प्रवरोऽयं जनार्दनः सामवेदस्तु वेदानां महादेवस्तु योगिनां प्रणव सर्वमन्त्राणां नारेणां पार्वती यथा तथा रसानां प्रवरः सदा चेक्षुरसो मतः। मम तस्मात् परां लक्ष्मीं प्रयच्छ गुडपर्वत सुरासुराणां सर्वेषां नागयक्षर्क्षयन्त्रिणां विनाशश्चापि पार्वत्यास्तस्मान् मां पाहि सर्वदा। अनेन विधिना यस्तो दद्याद्गुडमयं गिरिं सम्पूज्यमानो गन्धर्वैर्गौरीलोके महीयते। पुनः कल्पशतान्ते तो सप्तद्वीपाधिपो भवेत्। आयुरारोग्यसम्पन्नः शत्रुभिश्चापराजितः आसीद्राज्ञी महाभागा सुलभा नाम सुव्रता। मरुत्तस्य प्रिया भार्या रूपयौवनशालिनी तस्य भार्या शतान्यासन् सप्तराज्ञो महात्मनः। तादास्य इव वाक्यानि कुर्युस्तस्या सदैव हि मुखावलोकनकरो राजा तस्य च सा प्रिया। अथ कालेन महता दुर्वासा ऋषि सत्तमः आजगाम तदभ्यासं भ्रममाणो यदृच्छया। तस्याथ षत्क्रियां कृत्वा दत्त्वा चार्घं यथाविधि पप्रच्छ सुलभा विप्रं दुर्वास समकल्मषम्। सुलभोवाच केन पुण्येन भगवन् मम राजा प्रियङ्करः मुखावलोकनपरो वशे तिष्ठति सर्वदा। सपत्न्यश्च मम ब्रह्मन् सदा प्रियहिते रताः एतदाचक्ष्व भगवन् परं कौतूहलं मम। दुर्वासा उवाच शृणुष्व वै तासु भ्रूरात्मवृत्तं पुरातनं जानामि सर्वं सुभगे तव वृत्तमशेषतः। त्वमासीर्वैश्यमहिषी गिरिव्रजपुरे पुरा धार्मिका सत्यशीला च पतिव्रतपरायणा। तत्र श्रुतस्त्वया वत्से ब्राह्मणानां समीपतः
पुरादानविधिकृत्स्नः स्थितया पति सन्निधौ विशेषतस्तत्र विप्रैः कथितो गुडपर्वतः दत्तश्चापि त्वया पुत्री सम्भृत्य विधिवत्तदा तस्य दानस्य माहात्म्यात् त्वया भुक्तं वरानने राज्यं जन्मानि चत्वारि निस्सपत्नम् अनाकुलम् अन्यानि 7 जन्मानि तव राज्यं भविष्यति सौभाग्यमतुलं चैव रूपमारोग्यमेव च भूतं चैवम् अवश्यं च गुडपर्वतदानजम् कथा तव वरारोहे यास्ये त्वं भव पुत्रिणी तस्मादेयमिदं दानं फलमुत्तममिच्छत गतिं च शाश्वतीं लेभे सौभाग्यं रूपमेव च दानमेतत् प्रशंसन्ते स्त्रीणां राजन् विशेषतः पूर्वोक्तं च फलं प्राप्य कृतकृत्योऽभिजायते कृष्णेष्टसुन्दरधरी श्रवणाकुलेन गन्धर्वसिद्धवनिता शतसेवितेन दत्तेन भारतविधानवता सदैव गौरीप्रसादमुपयाते गुडाचलेन गौरीप्रसादमुपयाते गुडाचलेन इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे गुडाचलदानविधिवर्णनं नाम 97 उत्तरशततमोऽध्यायः।